रिंशम् सम्भाषणम् रम्या प्रदर्शिनी तात अद्य प्रदर्शिनीम् द्रष्टुम् किं नगरम् गच्छामी कुत्र आयोजिता अस्ति किं भवान् स्थलम् जानाति प्रदर्शिनी स्थलम् अहम् जानामि गृहजनाः सर्वे गच्छाम अहं सार्धपञ्चवादने मम कार्यं समापयामि गच्छाम तात पश्यतु प्रदर्शिनी विविधवर्णरञ्जितेहि दीपैहि अलङ्कृता अस्ति अन्तह गच्छामह पश्यतु दण्डैहि विविधविन्यासकृतवन्थः अत्र पश्यतु शलाकाभिः चित्राणि कृतवन्तः तत्र गच्छाम एका पाञ्चालिका तस्याः स्नेहितैः सह क्रीडति अपराम् पश्यतु सखीभिः सह नृत्यति अन्या बालकैः युध्यति वत्स प्रदर्शिनीदर्शनार्थम् वयम् यत् आगतवन्तः तत् सार्थकम् अभवत् प्रदर्शिनीम् नूतनोपकरणैः सज्जीकृतवन्तः सन्ति अस्मिन् वर्षे प्रदर्शिनी समीचीना अस्ति अहो तत्र पश्यतु अम्ब देवीम् सम्यक अलङ्कृतवन्तः सन्ति अहो अपूर्वम् वर्णोपेतैः दीपैः अनेकाभिः मालाभिः पुष्पैः फलैः विविधैः शाकैः देव्याः मण्डपः अलङ्कृतः अस्ति अतः सः द्रष्टॄीणाम् सर्वेषाम् मनः आकर्षति प्रथमम् तत्र गच्छामः सत्यम् तत्र गच्छाम कञ्चित् कालम् स्थित्वा पश्यामः पुत्र भवन्तं प्रदर्शिनीविषयं कः उक्तवान् मम स्नेहिताः सर्वे दृष्टवन्तः ते माम् उक्तवन्तः परश्वः खलु यदि इच्छन्ति पुनः आगच्छाम गच्छाम इदानीम्